नित्यवासरसिकां तत्क्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्ग पद्मनाभप्रिया अलमेल्मङ्ग पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದಲ್ಲಿ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಅದರ ನೇರ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ಬಹಳ ಸೌಹಾರ್ದತೆಯಿಂದ ನಮ್ಮೆಲ್ಲರೊಂದಿಗೆ ಹಂಚಿಕೊಳ್ತಾ ಇದ್ದಾರೆ. ಇಂತಹ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರದಲ್ಲಿ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ ಸುಸ್ವಾಗತ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾಲ್ಗೊಳ್ಳೋಣ. ನಾವು ಮಾತ್ರ ಅಲ್ಲ, ನಮ್ಮ ಬಂಧುಗಳನ್ನು, ಬಾಂಧವರನ್ನು, ಮಿತ್ರರನ್ನು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳನ್ನಾಗಿ ಮಾಡಿ ನಮ್ಮ ಕರ್ತವ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ನಿಭಾಯಿಸೋಣ. ಇದೊಂದು ಅದ್ಭುತವಾದಂತಹ ಅವಕಾಶ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತುಕೊಂಡೇ ನೋಡುವ ಭಾಗ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಇಲ್ಲಿ ಬಂದಂತಹ ಭಕ್ತರಿಗೂ ಹಾಗೂ ಯಾರು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದಾರೆ ಆ ಭಕ್ತರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಅರ್ಚಕ ವರೇಣ್ಯರು ಪ್ರತಿನಿತ್ಯವೂ ಕೂಡ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸುತ್ತಾರೆ. ಆ ರೀತಿಯಾಗಿ ಸಂಕಲ್ಪ ಮಾಡಿದ ನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಎನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ, ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಆರಂಭಿಸಿದ್ದಾರೆ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ. ಈ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆಯ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣಧಾರಣೆ ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪೇತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ಅದಾದ ನಂತರ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ತಾಯಿಗೂ ಹಾಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯನ್ನು ಇರಿಸಿ ಮಾಲೆ ಅದರ ಮೇಲೆ ಬರುವಂತೆ ಮಾಡಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರಾದಿ ಅಭಿಷೇಕಗಳನ್ನು ಆಚರಿಸಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಹಾಗೂ ಭಗವಂತನಿಗೂ ಅರ್ಪಿಸುತ್ತಾರೆ. ತದನಂತರ 33 ಕೋಟಿ ದೇವತೆಗಳ ಪ್ರತಿನಿಧಿಯಾಗಿ ಅಗ್ನಿಕುಂಡದಲ್ಲಿ ಅಗ್ನಿಯ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಅಗ್ನಿಯನ್ನು ಸಾಕ್ಷಿಯನ್ನಾಗಿ ಮಾಡಿಕೊಂಡು ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆ, ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ, ಅದಾದ ನಂತರ ಅಕ್ಷತಾರೋಪಣೆ, ಮಾಲಾ ಪರಿವರ್ತನೆ, ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ನಾವು ವೀಕ್ಷಿಸಲಿದ್ದೇವೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ಸ್ತುತಿಸ್ತಾ ಇರ್ತಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಭಕ್ತರ ಗೋವಿಂದ ಗೋವಿಂದ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಅನ್ನುವಂತಹ ಪದ್ಮಾವತಿಯ ಹಾಗೂ ಶ್ರೀನಿವಾಸ ದೇವರ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡ್ತಾ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ಧನ್ಯರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತಿ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ. ಬ್ರಾಹ್ಮಣೇ ಸುಮತಗಮಹಿತಂ ಹೇನ ದೇವಾ ಪವಿತ್ರೇಣ ಆತ್ಮಾನಂ ಪುನತೆ ಸದಾ ತೇನ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯ ಪುನಂತು ಮಾಂ ರಾಜಾವತ್ಯಂ ಪವಿತ್ರಂ ಸದಾದ್ಯಾಮಗಮಹಿರಣ್ವಯಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಭೂತಂ ಬ್ರಹ್ಮ ಪುಣೀಮಹೇ ಇಂದ್ರಸ್ತನೇತೆ ಸಹ ಮಾ ಪುನಾತೋ ಸೋಮಸ್ವಸ್ತ್ಯ ವರುಣಸ್ಯ ಮೀಕ್ಷ್ಯಾ ಯಮೋ ರಾಜಾ ಪ್ರಮಣಾಭಿಪುನಾತು ಮಾ ಯಾದವೇದಮೋರ್ಜಯಂತ್ಯ ಪುನಾತೋ ಭೋರ್ಭುವಸ್ವಃ ತತ್ಸಂಯೋರಾವೃಣೀಮಹೇ गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं सन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्ति.
तदा चनस्तरेराचनेन्द्रादस्य उपोपेन्नमागवन्भोजयन्नुते दानं देवस्य पृच्छत आदित्येभ्यस्त्वा कदाचन प्रयच्छस्वपे निपाच जन्मानि पुरेयादित्यथवानन्दयन्द्रियमातस्ता अमृतं दिव्या आदित्येभ्यस्त्वा यज्ञो देवानां प्रत्येदिशुं नमादित्यासो भवता प्रलयन्ताः आवोर्वाचे समतर्वा विद्यादग्गोच्चद्यावारिवो वित्तरादादित्येभ्यस्त्वा विवस्वा आदित्यैषते सोमपेतस्तस्मिन्मत्स्वा तदस्मै नरो वजते तदादनयदा आदिर्दादम्बादे वापमश्रुतः पुमान् पुत्रो जायते विन्दते वश्वदा विश्वाहारपजयदते गृहे वाममद्यता वितर्वाममत्वा दिवे देवे वाममत्तं व्यग्रतावेः वामस्तहिक्षयत्तदेव भूरया धिया वामभाजज्जामा अजामरेः दोददा वित्रोजनोधाच्छनोमये देहे जन्वायज्ञं जन्वायज्ञपादम्बकायतवित्रत्वा पयामरेः दोदसर्मा आदप्रदष्टानो मृगदक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य एषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः पयामरेः दोति बृहस्पते सुदस्यते देवतोमा इन्द्रायन्द्रिया वा तपत्ने एवतो ग्रह औरुध्यासम् अहं परस्तादगमवस्थाद्यन्तरिक्षं ततो मे पिता स अहग्सूर्यां भजतो तदर्शाहं देवानां परमङ्गुहायते अग्ने वाक्पत्ने सजोर्देवेन तुष्ट्रा सोमं विपस्वाहा प्रजापातर्विषा आधिरेतो धारेतो मये देहे प्रजापातेस्ते वृष्टो रेतो दशो रेतो धामासीया पयामरेतो हरिरधिहारिरो जनो हरिभ्यान्त्वा हर्य अध्यानास्ता सकसो मायन्द्राय यस्ते देवसोमा सुशरर्भक्षो योगोदनेः तस्यादयिष्ठया जडत्तदस्थो मत्तदत्तस्य बाहोद उपाहोदस्य भक्षयामि इक्ष्वाहिकेतिना हरे वृषाणा कक्षप्रा अता आनयन्द्रसोमपागिरामुपश्रुतिञ्जरा पयामरेः तोषेन्द्र आयत्वादोलचिना एष तेजो निरिन्द्र आयत्वादोलचिने आदिष्टवृत्रहण्डतं यत्ता ते ब्रह्माणा हरे अर्वाचेन गते मनोग्रावा गुणोतु वग्धुना पयामरेः तोषेन्द्र आयत्वादोलचिना एष तेजो निरिन्द्र आयत्वादोलचिने इन्द्रमन्धरे एव हतो प्रायतिष्ठतपथम् ऋषीणाञ्चततेरुपायज्ञं च मानुषाणां पयामरेः तोषेन्द्र आयत्वादोलचिना एष तेजो निरिन्द्र आयत्वादोलचिने यस्मान्न जातः परो अन्योऽस्ति य आविवेश भुवानानि विश्वा प्रजापादिप्रदया सग्गररानस्त्रेण ज्योतिर्गर्दते तथोऽलसि इन्द्रसम्राड्वरोरज्जराजतौ ते भक्षं जगदुरग्राहेदं तयोरगमनो भक्षं भक्षयामि वाग्देवी जोषानादोमच्च द्रुपदजगप्राणेन स्वाहा अग्नायोग्गरिपवता सुवोर्जमिषं जनः आरेभादज्जदुच्छुनाम् पयामरेः तोऽस्यग्नय अत्वा वर्चते येषते योनिरग्नय अत्वा वर्चते अग्ने वर्चस्वन्वर्चस्वाग्रस्तं देवेष्वसि वर्चस्वानहं मानुष्येषभूयासम् अग्ने पवस्वस्मै वर्चस्सु वीर्यं तदध्रजं मयपोषम् पयामरेः तोऽस्यग्नय अत्वा वर्चते येषते योनिरग्नय अत्वा वर्चते अग्ने वर्चस्वन्वर्चस्वाग्रस्तं देवेष्वसि वर्चस्वानहं मानुष्येषभूयासम् उत्तिष्ठन्नो जगपीत्ते सुप्रे अवेपयः सोमामिन्द्रतमोषतं पयामरेः तोषेन्द्र आयत्तौ जात एष तेजो निरिन्द्र आयत्तौ जाते इन्द्र ओजस्वन्नोजस्वाग्रस्तं देवेष्वसि ओजस्वानहं मानुष्येषभूयासम् अदृश्रमस्तकेतवो विरस्मजो जनाौ अनो राजन्तोऽग्नजो ओजत पयामरेः तोजसूर्यायत्वा भ्राज एष तेजो नः सूर्यायत्वा भ्राजे
सूर्यव्राजस्वन्व्राजस्वागस्तं देवेश्वसि भ्राजस्वरहं मानुष्येषभूजासम् उदत्यं जातवेदसं देवं वाहन्ति केतवाः दृशे विश्वाय सूर्यं पयामृतोज सूर्यायत्तां भ्राजयेष तेजो नः सूर्यायत्तां भ्राजे सूर्यव्राजस्वन्व्राजस्वागस्तं देवेश्वसि भ्राजस्वानहं मानुष्येषभूजासम् चित्रं देवानामुदाकादनेकं चक्षुर्मित्रस्य वरो न स्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षग्सूर्य आत्मा जगतस्तस्तुषश्च पयामृहितोज सूर्यायत्तां भ्राजयेष तेजो नः सूर्यायत्तां भ्राजे सूर्यभ्राजस्वन्व्राजस्वागस्तं देवेश्वसि भ्राजस्वानहं मानुष्येषभूजासम् विना इन्द्रमृधो जगनीता यत्सप्रतन्यतः योऽस्माउ आविदासप्तदारङ्गमजातमाः पयामृहितोऽसीन्द्रायत्वा विमृधा एष तेजो निरिन्द्रायत्वा विमृध वाचस्पतिं विश्वकर्मा नमोतय मनोजिवं वाजे अद्याहुवेमा तनो विश्वानि हवानानि जोषद्विश्वसम्भोरवादे साधुकर्मा पयामृहितोऽसीन्द्रायत्वा विश्वकर्मणयेष तेजो निरिन्द्रायत्वा विश्वकर्मणे विश्वकर्मण्यभिषावावृधानस्वयं याजस्व पृथिवीमुतज्जाम् मुख्यन्तन्याभिधः सपत्राजिहास्माकं मघवाधूरिरस्तु पयामृहितोऽसीन्द्रायत्वा विश्वकर्मणयेष तेजो निरिन्द्रायत्वा विश्वकर्मणे विश्वकर्मण्यभिषावर्धानेन त्रातारमिन्द्रामकर्णोरजिद्यं तस्मै विधः समानमन्तपूर्वे रजमुग्रो यथा तत् पयामृहितोऽसीन्द्रायत्वा विश्वकर्मणयेष तेजो निरिन्द्रायत्वा विश्वकर्मणे पयामृहितोऽस्यग्नजत्वा गायत्रच्छन्दसङ्गृह्णामीन्द्रायत्वा दृष्टच्छन्दसङ्गृह्णामि विश्वेभ्यस्ता देवेभ्यो जगच्छन्दसङ्गृह्णाम्यो नट्टप्ते विघरः प्रेसेनान्तापत्पन्नाधो नामिककोणनानान्तापत्पन्नाधो नामि बन्धनानान्तापत्पन्नाधो नामि मध्वन्तमानान्तापत्पन्नाधो नामि शुक्रन्ता शुक्राधो नाम्यन्नो रूपे सूर्यश्च रश्मिषु ककुहग्रूपं रेषभस्य रोचते मृगस्तोमस्य पुरोगाः शुक्रः शुक्रस्य पुरोगाः यत्ते सोमादाभ्यं नाम जाग्रेभि तस्मै त्वा गृह्णामि तस्मै ते सोमसोमाय स्वाहा उषिक्तं देव सोमाग्ने प्रियं पातोपेः वसेत्तं देव सोमेन्द्रस्य प्रियं पातोपेः अस्मत्साखात्वं देव सोमविश्वेषां देवानां प्रियं पातोपेः प्राणायामे वर्चोदा वर्चते पवस्व्यानायामे वर्चोदा वर्चते पवस्व उदानायामे वर्चोदा वर्चते पवस्व वाचे मे वर्चोदा वर्चते पवस्व ततो दक्षाभ्यां मे वर्चोदा वर्चते पवस्व श्रोत्राय मे वर्चोदा वर्चते पवस्व चक्षुर्भ्यां मे वर्चोदसो वर्चते पवेथाम् आत्मने मे वर्चोदा वर्चते पवस्सौजाते मे वर्चोदा वर्चते पवस्वायुषे मे वर्चोदा वर्चते पवस्व विश्वाभ्यो मे प्रजाभ्यो वर्चोदसो वर्चते पवेथाम् कोऽसि कतमोऽसि कस्य आसि को नामा आसि यस्याते नामामन्मह्यन्ता सोमेनाते दृपामां भूर्भुवस्सस्व प्रजा प्रजया भूयासं सुवीरो वीरैः सुपोषः पोषैः उदत्यं जातवेदसं देवं वाहन्ति केतवाः ऋजे विश्वाय सूर्यं चित्रं देवानामुदागादनेकं चक्षुर्मित्रस्य वरो न स्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षग्सूर्य आत्मा जगतस्तस्तुषश्च अग्नेन या सुपथा राजे अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्पञ्चो हरानमेनो भोजष्टान्तेन मा भुक्तिं विधेम अयन्नो अग्निर्वरेवत्कनो त्वयं मृधः पुरयेत प्रबिन्दन् अयं वाजा अञ्जयतु वाजः दाता अयज्ञसत्रो अञ्जयदजरगेषानः स्वाहा रूपेण वो रूपमभ्यागां ततो वो विश्ववेदा विभाजतो
ऋतस्यापथा प्रेता चन्द्रदक्षिणाः विश्वपश्यव्यन्तरिक्षं यदस्वदश्चैः ब्राह्मणमद्यवेदेय पितृमन्दं पैतृमद्यमशेमाश्रयजग्गसुधातो दक्षिणम् अस्मन्द्रातादेवत्रागच्छ प्रदाता रमावीश अग्नय अत्वामख्यं वरुणो ददातु सोमृतत्तमस्यात् आयुर्दात्रये धिमजो मख्यं प्रतिग्रहेत्रे रुद्रायत्वामख्यं वरुणो ददातु सोमतत्तमस्यात् कानो दात्रये धिमजो मख्यं प्रतिग्रहेत्रे प्रगत्पदाय त्वामख्यं वरुणो ददातु सोमतत्तमस्यात् त्वद्दात्रये धिमजो मख्यं प्रतिग्रहेत्रे यमाय त्वामख्यं वरुणो ददातु सोमतत्तमस्यात् अयो दात्रये धिमजो मख्यं प्रतिग्रहेत्रे को दात्कस्मादात् कामो दात्कामाजादात् कामो दाता कामप्रतिग्रहीता कामहिदत्ते तपा काम सदा वो न जामहे तमिन्द्रनो मनादाने जगोभिः सग्गसूरभिर्मघवान् सग्गस्वस्त्या सम्ब्रह्मणा देवगतं यदत्यसं देवानाग्गसुपतौ यज्ञयानां संवत्सरपयसा सन्तनोभिरगन्महिमनासा सग्गशिवेन तुष्टा सुदत्रो विदधातु राजो नो माष्टुतन्वो यद्विलिष्टम् धाता राजिस्साभितयदञ्जोषन्तां प्रजापादर्णधिपा देवो अग्निः तुष्टा विष्टुं प्रजया आसग्गररानो यजमानाय द्रवीणं ददातु सुगावो देवाः सदाना अकर्मज आजग्मेदग्गसवानं जुषानाः भरामाना वहामाना हवेग्यश्चस्मे दत्तवसवो वसूनि या आवाहवसतो देवदेवाग्गस्तां प्रेरायस्वे अग्न्यसदस्ते यक्षिवाग्गसप्पपिवाग्गसस्त विश्वेशं घर्मङ्गस्वरातिष्ठतानो भयग्गहित्वा अप्रयतयज्ञ अस्मिन्नग्ने होतारवव्रेणे महीः वृधागया हृदागुदादमिष्टा प्रजानन्यज्ञमुपायाहि विद्वान् देवागातविदो गातमित्वा गातमेत मनादस्पद इमं देव यज्ञस्वाहा वातेदाः यज्ञा यज्ञं गच्छ यज्ञपातिं गच्छ स्वांयोनिं गच्छ स्वाहा एष ते यज्ञो यज्ञपते सगतोक्तवागः सर्वावीरस्तञ्जोरस्य स्वाहा माहेभ्योर्मावृदागः उरुग्हि राजा वरोणचकार सूर्याय पन्थामन्वे तवाउ अपदे पादा प्रतिधातवे करुतापा भक्ता हृदया विदश्चित् समुद्रे देहतां सन्तोषदेरुतापाः यज्ञस्य त्वा यज्ञपदे सोक्तोक्तौ नमो वाके वेदेमजत्स्वाहा देवी राभयेषवो गर्भस्तग्ग सुप्रेतग्ग सुभृतं विभृता देवासो महिषते लोकपरे च वक्षिसञ्चः वक्षि अवावृतनजं पुरनचरुराचनजं पुनः अवादेवैर्देवकृतमेनो याचमवमर्तैरमत्यागतं पुरुराप्नो देवर्षस्वाहे देवानाग्रसमिदासि येजासतसामास्य गर्भो जराजोनाथः यथायं वायुरेजासि यथा समुद्रे जत्ते वायं दधामास्य अस्रज्जरायोनाथः यस्यास्ते यज्ञयो गर्भो यस्यायोनिर्हिरण्यये अंगान्यक्रोधायश्च तं मात्रा समाजेतमङ्गस्वाहा पुरुदस्मा विशोरोपयन्दोरं धर्मा हिमानामानञ्जदेराः
एकापतेऽन्तिपदेऽं द्रपदें चतुष्पदेमट्टापातें भवनानप्रदन्ताग्स्वाहा मरुतो यश्च यक्षये पाथादिवो वेमगतः रसो गोपातामोजनाः महीद्यौ प्रेतवेदान इमं यज्ञं मे मक्षतां वृदान्नो परे एमभिः आजिग्रकलथं मक्यात्वा आविसन्तिन्दावः पुनारोज्जानवत्तस्थानसहस्रं दक्षोरुदारापयस्त्वते पुनर्मावेशताद्रयिः अव्येकां यलेरन्ते चन्द्रे ज्योतिदीते तरस्त्वते महिविश्रोति एताते अग्ने नामानि देवेषो मासुगतं ब्रोतात् इहरतेरिहरामद्यमिहदतेरिकस्वधृति स्वाहा उपसजं धरुणं मात्रे धरुणो मातरन्धयन् राजस्पोषामस्मादोधीधरत् स्वाहा अगन्मज्योतिरमुत अभोमदिवं पृथिव्या अद्यारुहाम अभिधामदेवान् स्वर्ज्योतिः युवन्तमिन्द्रापर्वता परो युधायो न पृतन्यातपतन्तमिद्धातं वज्रे धर्मादरश्रेष्ठविश्वतः भूर्भुवः प्रजा प्रजया भूजासम् सुवीरो वीरैः सुपोषपोषैः परमेष्टभिधेद प्रजापातव्याचव्याहृतायाबन्धो अच्छेदः सविता तन्याम् विश्वकर्मादीक्षायाम् पूषासो मक्रयण्याम् इन्द्रस्य मरुतश्च क्रयायोपोत्थितः असुरपण्यमानो मित्रक्रीतः विष्टुस्यपिविष्ट ऊरा आसन्नो विष्टुर्नरन्देश प्रोक्यमानः सोमागतो वरुण आसन्द्यामासन्नः अग्निराग्नेद्रयन्द्रो अविर्धाने अथर्वोपावह्यमानो विश्वे देवा अग्रशुर्नप्यमानेषु विष्णोराप्रेतपा अप्यायमानो यमः सूयमानो विष्णुः सम्भ्रियमानः वायुः पूजमानः शुक्रपूतः शुक्रक्षेरक्षेर्मन्त्रे सक्तस्येः विश्वे देवाच्छामशेषोन्निहितोऽसर्वो मायोद्यातः रुद्रो हुजमानो पातोऽभ्यावृत्तो न चक्षा प्रतिज्ञातो भक्षपीतपितरो नारासक्तः साध्यमानः सिन्धूरवभृतायोध्यातः समुद्रो अभ्यवह्यमानः सलिलप्लप्लुतः रजो रोजासा स्खभिता रजा अग्रसिवीर्यभिर्वीरता माधविष्टा यावत्ते अप्रातीतातोभिर्विष्णो अकन्वरो न पूर्वहूतौ देवान् दिवामगण्यग्रस्ततो माद्रवेणमष्टो मनुष्य आनन्तरिक्षमगण्यग्रस्ततो माद्रवेणमष्टो पितॄन् पृथिवीमागण्यग्रस्ततो माद्रवेणमष्टो यङ्कञ्च लोकमगण्यग्रस्ततो मे भद्रमाभूत् उपेति अस्यति अस्कन्धाय अस्कन्नं हि तत् यद् बर्हिषि स्कन्दति असो इति बर्हिषदमिति बर्हिषदं एव येनं करोति पराङ् येति वर्तते अध्वर्युः पशोः संज्ञप्यमानादिति संज्ञप्यमानात् पशुभ्य इति पशुभ्यः एव तत् नीतिन्हुते आत्मनः अनाव्रस्कायेत्यनाव्रस्काय गच्छति श्रियं प्रेति पशून् आप्नोति यः एवं वेद पश्चाल्लोकेति पश्चात् लोका वै एषा प्राची उदानीयत इत्युतो आनीयते यत् पत्नी नमः ते आतानेत्या आताना इति आह आदित्यस्य वै रश्मयः आताना इत्या आतानाः तेभ्यः एव नमः करोति अनर्वा प्रेति इति आह भ्रातृव्यः वै अर्वा भ्रातृव्यापनोत्या इति भ्रातृव्या अपनोत्यै घृतस्य कुल्याम् अन्विति सः प्रजयेति प्राजया सः राजः पोषेण इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते आपः देवीः शुद्धा युव इति शुद्धा युवः इति आह यथा यजुरिति यथा यजुः एव एतते पशोः वै आलब्धस्येत्यालब्धस्य प्राणानिति प्राणान् सुगृच्छति वाक् ते येति व्यायता प्राण इति प्राणः ते येति व्यायताम् इति आह प्राणेभ्य इति प्राणेभ्यः एव अस्यासुजं समयति सा प्राणेभ्य इति प्राणेभ्यः अधीति पृथिवीं सुगुप्रेति विशति सा
अहोभ्यामित्यहः भ्याम् इति नीति नयति अहोरात्राभ्यामित्यहः रात्राभ्याम् एव पृथिव्यै शुचं समयति ओषधे त्रायस्वा एनं स्वधित इति स्वाधिते मा एनं हिगंसीः इति आह वज्रः वै स्वधितिरिति स्वाधितिः शान्तिः पार्श्वतः एति छति मध्यतः हि मनुष्याः आच्छन्तीत्या आच्छन्तिरस्तीनं येति छति अनुचीनं हि मनुष्याः आच्छन्तीत्या आच्छन्ति यावर्त्या इति वि आवर्त्यै रक्षसां भागः असि इति सविमतः बर्हिः अक्त्वा अवेति अस्यति अस्मा एव रक्षागंसि निरवदयत इति निः अवदयते इदम् अहं रक्षः अधमं तमः नयामि यः अस्मान् द्वेष्टि यं च वयं द्विष्मः इति आह द्वौ वा पुरुषौ यं च एव द्वेष्टि यः च एनं द्वेष्टि तौ उभौ अधमं तमः नयति इषे त्वा इति वपाम् उदिति खिदति इच्छते इव हि एषः यः यजते यद् उपतृञ्जादित्युपतृञ्जात् रुद्रः अस्य पशून् घातुकः स्यात् यत् न उपतृञ्जादित्युपतृञ्जात् अयथा स्यात् अन्यया उपतृणत्तीत्युपतृणत्ति अन्यया न धृत्यै घटेन द्यावा पृथिवी इति द्यावा पृथिवी प्रेति ऊर्ध्वाधाम् इति आह द्यावा पृथिवी इति द्यावा पृथिवी एव रसेन अनक्ति अच्छिन्नः प्रायः सुवीर इति सुवीरः इति आह यथा यजुरिति यथा यजुः एव एतत् क्रूरम् इव वै एतत् करोति यत् वपाम् उत्खिदतीत्युतो खिदति उरु अन्तरिक्षम् अन्विति इति आह शान्त्यै प्रेति वै एषः अस्मात् लोकात् चवते यः वशं मृत्यवे नीयमानम् अन्वारभत इत्यनु आरभते वपाश्रवणी इति वपाश्रवणी पुनः अन्वारभत इत्यनु आरभते अस्मिन् एव लोके प्रतीति तिष्ठति अग्निना पुरस्तात् एति रक्षसा अपहत्या इत्यपहत्यै अथो इति देवताः एव हव्येन अन्विति एति न अन्तमम् अङ्गारम् अतीति हरेत् यत् अन्तमम् अङ्गारम् अतिहरेदित्यति हरेत् देवताः अतीति मन्येत वायो इति वीति इहि स्तोकानाम् इति आह तस्मात् विभक्ता इति विभक्ताः स्तोकाः अवेति वज्यन्ते अग्रं वै एतत् पशूनां यत् वपा अग्रम् ओषधीनां बर्हिः अग्रेण एव अग्रं समिति अर्थयति अथो इति ओषधीषु एव पशून् प्रतीति स्थापयति स्वाहाकृतिभ्य इति स्वाहाकृतिभ्यः प्रेति इष्या इति आह यज्ञस्य समिष्ट्या इति समिष्ट्यै प्राणापानामिति प्राणा अपानौ वै एतौ पशूनां यत् पृषदाज्यमिति पृषत् आज्यम् आत्मा वपा पृषदाज्यमिति पृषत् आज्यम् अभिघार्येत्यभिघार्य वपाम् अभीति घारयति आत्मन् एव पशूनां प्राणापानामिति प्राणा अपानौ दधाति स्वाहा ऊर्ध्वनभसमित्यूर्ध्वनभसं मारुतं गच्छतम् इति आह ऊर्ध्वनभा इत्यूर्ध्वनभाः अस्म वै मारुतः देवानां
वपाश्रपणी इति वपाश्रपणी प्रेति हरति तेन एव इति प्रेति हरति विशोचि इति प्रेति हरति तस्मात् विश्वञ्चौ प्राणापानामिति प्राणा अपानौ रोचनो रोचमानः शोभमानः कल्याणः వంతురాలు ఈయల మేల్మంగ గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయల మేల్మంగ గుట్టుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయల మేల్మంగ కుటుకలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయల మేల్మంగ
असन्ते नर्तुना देवाः वसवस्त्रवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मेण देवा ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहता यशसा बलम् हविरिन्द्रे वयो दधुः वर्षाभिरऋतुनादित्याः स्तोमे सप्तदशे स्तुतम् वैरूपेण विसोजसा हविरिन्द्रे वयो दधुः शारदेन ऋतुना देवाः एकविकं सर्वभवस्तुतम् वैराजेन श्रिया श्रियम् हविरिन्द्रे वयो दधुः हेमन्ते नर्तुना देवाः मरुतस्तृणवे स्तुतम् बलेन शक्वरी सहः हविरिन्द्रे वयो दधुः शैशिरे नर्तुना देवाः त्रयस्त्रिगुंसे मृदङ्गस्तुतम् सत्येन रेवती क्षात्रम् हविर्यो दधुः यो दीक्षामदिरे जयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्या प्राणाः प्राणादीक्षा रेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। భాగ్యంబు దేవర చిత్తము మాకు
అడరి కప్పురపు పలుకందియగా అడపంబు సతి వీడే మవధరింపు మటంచు అడరి కప్పురపు పలుకందియగా కడకంట చూడదిదే కాతాళము మరపో కడకంట చూడదిదే కాతాళము మరపో పడతి ఎప్పుడు నీ పాదం బులానా
ನಮೋ